श्रीगुरुभ्यो नमः। हरिः ओं। नेत्राज्ञः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मत्स्योदयाय नमः त्रिविक्रमाय नमः वामनाय नमः सूर्याय नमः ऋषिकेशाय नमः लोकनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अलोक्षिताय नमः नरसिंहाय नमः स्थाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः। विष्णुप्रमोदिसाचः एते मम बालकाः एते साम्राज्यं ब्रह्मगमसमारम्भे त्वं भोः ओं भवः ओं स्वाहा ओं महः ओं जनः ओं तपः ओं सत्यं ओं मिथ्यावतिरेकण्यं भर्गो देवश्रीमहे देवयो नः प्रचोदयात् त्वमापो ज्योतिरसमृतं ब्रह्मभूर्भुवस्वं श्री भगवताग्नेया भगवत्प्रीत्यर्थं सुमेतोगणे द्वितीयमुहूर्ते श्री महाविष्णुराज्ञेया ब्रह्मणस्याद्ब्रह्मणः द्वितीयवराध्ये श्वेतवराहकल्पे वैवस्वन्मन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भद्रगण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानः श्रीप्लवनामसंवत्सरे शुभपक्षे शुभदिवसे शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषेण दृष्टायामस्यां शुभदत यजमानस्य गोत्रस्य नन्दस्य गौतमसुभद्रस्य गोपालाचरणं सत्यवतिनाम्यस्य जाम्येनाम्यस्य धामेनं सहकुटुम्बानं गौतमसुभद्रस्य मणिरामाचरणस्य लक्ष्मीनरसिंहनं सहकुटुम्बानं गौतमसुभद्रस्य कृष्णमाचरणस्य सूर्यमणिनन्दस्य ऐश्वर्यनन्दस्य हेमन्तं सहकुटुम्बानं ब्रह्मऋषिभद्रस्य अमर्दिनन्दस्य कल्याणिनन्दस्य अक्षलक्ष्मणं रतिकानं सहकुटुम्बानं सनातनगोत्रस्य अशोकचारिणन्दस्य लक्ष्मीबाईनन्दस्य सन्तोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानं उपनेलगोत्रस्य अशोकयादवनन्दस्य रूपारिनन्दस्य कौशिकनन्दस्य तुरलयादवनन्दस्य सहकुटुम्बानं सुवर्णसुगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशाल्यनं सहकुटुम्बानं पालकुलगोत्रस्य वेङ्कटरमणारिणं श्रीदेवीनन्दस्य साईमनस्विनन्दस्य साईमनोजानं सहकुटुम्बानं श्रीशैलगोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य श्रीरामसाईनन्दस्य कृष्णसाईनं सहकुटुम्बानं पालकुलगोत्रस्य कृष्णारेड्डन्दस्य उमानन्दस्य साईप्रीतमरेड्डं सहकुटुम्बानं मेघनगोत्रस्य शरत्चन्द्ररेड्डन्दस्य सुप्रियानन्दस्य विकानन्दस्य भगवान् रेड्डन्दस्य शोभानन्दस्य सहकुटुम्बानं उर्दुनगोत्रस्य हर्षवर्धनरेड्डन्दस्य महेशानन्दस्य नरसिंहरेड्डन्दस्य हिनुमचनं सहकुटुम्बानं सांख्यानन्दस्य श्रीशरणन्दस्य विजयलक्ष्मणन्दस्य श्रीकान्तनन्दस्य अनुचरन्दस्य वर्णिकानन्दस्य श्रीकान्तनं श्रवन्तिनन्दस्य दाहसनं सात्विकनं सहकुटुम्बानं कश्यपगोत्रस्य मुकेशदेशिकं सोनिनन्दस्य विकासान्त अभिषेकं सहकुटुम्बानं चिरकुमलगोत्रस्य महिपालरेड्डन्दस्य मञ्जरेण यशवन्तरेड्डं कवितनं सहकुटुम्बानं सर्वसेनगोत्रस्य मनोचरिणन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालादेवीवेङ्कटं सहकुटुम्बं दामल्यगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मणं सहकुटुम्बानं अगवानस्य गोत्रस्य वंशीकृष्णस्य हिमदनं सहकुटुम्बानं वैद्युतिमहाराष्ट्रगोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुमार्गं निवासयानं सहकुटुम्बानं रुद्रसिद्धगोत्रस्य विकासानन्दस्य पावनेनन्दस्य लक्ष्मीचरणस्य वैभवनं सहकुटुम्बानं नक्षत्रगोत्रस्य भानुशङ्करनायनन्दस्य अनितनायनन्दस्य रवि आनन्दनायनन्दस्य अनितनायनन्दस्य सहकुटुम्बानं मिग्लुपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यनन्दस्य माधवनं सहकुटुम्बानं विपलगोत्रस्य नागवेन्द्रसंजीवनन्दस्य मोनिकानन्दस्य ज्ञानचन्द्रानन्दस्य वेङ्कटरमणस्य श्यामरानं सहकुटुम्बानं जनकगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य महेश्वरं सात्विकान्तं मन्युकान्तं मनमानं सहकुटुम्बानं वैडिपालगोत्रस्य बाबरानन्दस्य शिवकुमारनन्दस्य कृष्णकुमारनन्दस्य विनयकुमारनन्दस्य दीप्तिमारनन्दस्य प्रियानन्दस्य रोहितानं सहकुटुम्बानं पद्मनीलगोत्रस्य सत्यनारायणं चन्द्रकलानन्दस्य नवीनकुमारनं सुनीतानन्दस्य सहर्षं लक्ष्मीनारायणं सहकुटुम्बानं यालकुलगोत्रस्य मोहन रेड्डन्दस्य वाणीनन्दस्य ऋषिकेशरेड्डं सहकुटुम्बानं चलकुनालगोत्रस्य वेणुगोपालरेड्डन्दस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डन्दस्य हरिवर्धनरेड्डं सहकुटुम्बानं वसुनेलगोत्रस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरितेजनं सुब्बारानन्दस्य वेङ्कटरमणं सहकुटुम्बानं भारतगोत्रस्य फणिदानन्दस्य देशनन्दस्य वेङ्कटश्रीकान्तं सहकुटुम्बानं कौण्डिन्यगोत्रस्य नरेन्द्रगौनन्दस्य अनितानन्दस्य ऋषिधरगौनन्दस्य अतीशगौनन्दस्य उज्जलितानन्दस्य आदित्यगौनन्दस्य कृतिकानन्दस्य विनयकुमारगौनन्दस्य अवन्तिकानन्दस्य सहकुटुम्बानं गौतमगोत्रस्य श्रीधरगौनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानं कौण्डिन्यगोत्रस्य
नागभूषणं गौणं स्वरूपिणं साहित्यजगौणं संगीतं सहकुलं जगदापतिगोत्रस्य वेंकटराममूर्तिरण्यशरणं पंचमं सहकुटुम्बनं रामानुजगोत्रस्य संजीवनं श्रावणं श्रेयांसनं सहकुटुम्बनं भाषणलंबरगोत्रस्य नागराजनं श्रीलतानं शिवकुमारां साकंख्यानं सहकुटुम्बनं रविकुलगोत्रस्य चंद्रमौळिनं वकुला देवीनं रुद्रीनां सुष्मानं निर्विनं सहकुटुम्बनं नागस्य गोत्रस्य चंद्रस्वरूपादानं प्रवालिनं जयानं सहकुटुम्बनं निजनकुलगोत्रस्य ईश्वर रावणं सत्यवदिनं लोकेशं नंदनं गुरुचरितं मिहिरनं किशोरनं श्रीयतं निखिलानं निखितानं गांधीनं नीतनं विजयश्रीनं सहकुटुम्बनं आत्रेयगोत्रस्य सूर्यनारायणमूर्तिनं करुणकिरणं गोत्रस्य कनकराजनं सीतानं ऋत्विकं तैलक्यं सहकुटुम्बनं मुकुनिलगोत्रस्य शिवशंकररेड्डं जोशनं साईष्ठानं अभिरामं सहकुटुम्बनं जिलकरगोत्रस्य रोहनकुमारं पद्मावती किरणमयं चालुमं सहकुटुम्बनं प्रतिष्ठमहाराजगोत्रस्य पवनकुमारं पद्मावती किरणमयं चालुमं सहकुटुम्बनं वशिष्ठमहाराजगोत्रस्य किरणकुमारं प्रियकरणं उक्षितानंद देव रामानंद सहकुटुम्बं दक्षिणमहामुनिगोत्रस्य शंकरानंद लक्ष्मीदेवानंद मनोहरनंद भानुतेजनंद मिहिरनं गौतमं सहकुटुम्बं मार्कण्डेयगोत्रस्य अक्षरानं सुवर्णं संहितानं चिरितानं सहकुटुम्बं वाल्मीकिगोत्रस्य साम्बशिवदीपकमन्दिरं जलदानं श्राव्यानं श्रुतिनं प्रभा देवीनं सहकुटुम्बं वशिष्ठमहाराजगोत्रस्य साईगणेशस्य श्रावणं श्रीहानं सहकुटुम्बं मार्कण्डेयगोत्रस्य राममोहनं रेणुकानं साईदीक्षानं प्रीतिनं सहकुटुम्बं छन्दकुलगोत्रस्य संजोषिनं वेंकटनाथं सहकुटुम्बं गौतमगोत्रस्य पट्टाभि रामाशरणं माधवेन सहकुटुम्बं भार्गवगोत्रस्य रविचन्द्रनं रामानुजनं सहकुटुम्बं गौतमगोत्रस्य पट्टाभि रामाशरणं माधवेन सहकुटुम्बं भार्गवगोत्रस्य रविचन्द्रनं रामानुजनं सहकुटुम्बं आत्रेयगोत्रस्य हेमंसनं लक्ष्मीदीपनं लक्ष्मीप्रत्यनं सहकुटुम्बं निजगोत्रस्य रवीन्द्रनाथ रेड्डं सुभाषं निहारिका रेड्डं कार्तिकरेड्डी नागोकर नागलक्ष्मण सहकुटुम्बं कश्यपगोत्रस्य अनंतं सहकुटुम्बं कश्यपगोत्रस्य प्रवीणकुमारं अमानं दत्तुलं मानसेनं सहकुटुम्बं मुत्यंबेडगोत्रस्य सरोजिनी भायानं भाग्यानं श्रीनिवासनं पुलिगोत्रस्य राजेन्द्ररामस्य निर्मलनिर्देशं गणेशं सहकुटुम्बं प्रसाद अभिषेकं रेणुका मैत्रं रेयांसं सहकुटुम्बं भारद्वाजगोत्रस्य दत्तुषानन्तमानक विनायकं सहकुटुम्बं मार्कण्डेयगोत्रस्य श्रीकान्तादेशा महेश्वरं अखिलं मारुषं सहकुटुम्बं सोलरगोत्रस्य विश्वनाथ प्रताप यादवनन्दस्य सदनानन्दस्य श्रेयांश यादवनन्दस्य निरीक्ष यादवनं सहकुटुम्बं पशुपनेटगोत्रस्य अशोककुमारं शारदानन्दस्य हरीशं विक्टोरियन दियानं स्निग्धानं सहकुटुम्बं पांडवगोत्रस्य बालकृष्णनन्दस्य मंजुळं नेरदं देयसनं मेयसनं देवांशं सहकुटुम्बं बडगुरुगोत्रस्य सत्यवती देवीनन्दस्य मणिकुमारं श्रीगौरनन्दस्य निष्कलं अर्जुननन्दस्य भारतसर रमेश्वर श्रीकान्तं सहकुटुम्बं सुगर्लगोत्रस्य देयानन्दस्य वरलक्ष्मीनन्दस्य वाणीसनन्दनन्दस्य नागराज यादवनं सहकुटुम्बं पुरामालगोत्रस्य रोशननन्दस्य इंदुनन्दस्य अखिलं निष्ठानं सहकुटुम्बं अनुगुलगोत्रस्य साईकिरणनन्दस्य प्रतिभानं षण्मुखनन्दनं सहकुटुम्बं कोसलगोत्रस्य नरसिंहानन्दस्य विजयलक्ष्मीनन्दस्य चन्द्रशेखरं नतानं सहकुटुम्बं कुशलगोत्रस्य गीतश्रीनन्दस्य राजं चन्द्रहासनं गुणकामिनं सहकुटुम्बं भारद्वाजगोत्रस्य रतन बालन संजय ऐश्वर्य महिषा कार्तिकेयनं सहकुटुम्बं शंकररावनन्दस्य शोभा राणीनन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशं दियानं सहकुटुम्बं कौंडिन्यगोत्रस्य जयराम गौरनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धनं सहकुटुम्बं चंद्रपालगोत्रस्य हरिप्रसाद रेड्डं ज्योतिर्जितेन्द्र प्रसाद मुनिप्रसाद रेड्डं सहकुटुम्बं परशुरामगोत्रस्य जयकुमारं दत्तदेवनं मारुतं आर्यनं सहकुटुम्बं कौंडिन्यगोत्रस्य
वासुगौणन्दिस्य काव्यनन्दिस्य प्रणवनन्दिस्य जयकुमार भारतवर्षस्य हनुमंत रावणन्दिस्य लक्ष्मीनन्दिस्य पार्थानन्दिस्य स्वातिनन्दिस्य रुक्मिणं साहित्यनं सहकुटुम्बानं सनातनवर्षस्य रघुचारिणन्दिस्य लावण्यनन्दिस्य दीपकन्दिस्य अवन्नन्दिस्य चन्दुचारिणं सहकुटुम्बानं सनातनवर्षस्य लोकश्रीनन्दिस्य ऋणन्दिस्य व्यञ्जनं जयमानं सहकुटुम्बानं द्रोणावर्तस्य कोटीश्वर रावणस्य केशकुमारनन्दिस्य वेङ्कटसायिनन्दिस्य हर्षितानं सहकुटुम्बानं गार्गीगोत्रस्य सन्ध्यानं नवीनं च भास्करं सहकुटुम्बानं पालकैगोत्रस्य सोमयनन्दिस्य रूपादेवीनन्दिस्य शरण्यनन्दिस्य लितीशानं लिलीशानं सहकुटुम्बानं शिवगोत्रस्य सायिकरणन्दिस्य हेमनतनं शैलजनं पद्मनं सहकुटुम्बानं मित्रपालगोत्रस्य सुधाकरणं जलोदनन्दिस्य सहकुटुम्बानं टंगुटोरी गोत्रस्य वरुण कुमारेण दुष्टान् कन्यानं मदन मोहन रेड्डं गोरक्षे देवनं सहकुटुम्बानं गललेना अवेचिंदे करेना कौंडिन्य गोत्रस्य हलचक्रं गौडनन्दिस्य राजेश्वरनन्दिस्य हर्षवर्धन गौडनं सहकुटुम्बस्य सनातन गोत्रस्य सिद्धार्थनन्दिस्य प्रियदर्शनन्दिस्य शोभानन्दस्य सहकुटुम्बानं मोदनगोत्रस्य रामगोपालरेड्डन्दिस्य श्रावणनन्दिस्य गोवर्धनरेड्डन्दिस्य विजयलक्ष्मण सहकुटुम्बानं कुमरनगोत्रस्य अच्युतरेड्डन्दिस्य पद्मानन्दस्य राजेशरेड्डन्दिस्य अमृतनं सहकुटुम्बानं पेदबालगोत्रस्य रविशङ्करनन्दिस्य रजनीनन्दिस्य उमामहेश्वरनन्दिस्य विजयलक्ष्मण सहकुटुम्बानं मधुष्टगोत्रस्य विश्वनाथ रवीन्द्रनन्दस्य निर्मलानन्दस्य अभिजित्नं सहकुटुम्बानं भारद्वाजगोत्रस्य मधुनारायणं निखिलानं सहकुटुम्बानं काश्मीरगोत्रस्य रमादेवीनन्दस्य ममोदनन्दस्य सूर्य रावणन्दस्य सहकुटुम्बानं कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लं राजशर्मानन्दस्य मीनाक्षी देवीनन्दस्य तेजश्रीनं सहकुटुम्बानं टंगुटोलगोत्रस्य अंतश्रेड्डिनन्दस्य उषश्रीनन्दस्य अंजनेरेड्डिनन्दस्य प्रज्यतिरेड्डिनं सहकुटुम्बानं कौंडिन्यगोत्रस्य वासन्तिगौडनन्दस्य सायुज्योतिनन्दस्य दीपांशुगौडनन्दस्य दक्षिणं सावित्रीनं सहकुटुम्बानं मुमुगौडगोत्रस्य वीरप्रवीणनन्दस्य चैतन्यनन्दस्य आरक्ष निर्वाणं सहकुटुम्बानं शिवगोत्रस्य संजयकुमार शल्लानं सूर्यकुमारं कार्तिकेयनं सहकुटुम्बानं नागेन्द्र महाशिवगोत्रस्य अनित कुमारनन्दस्य मनीषनं रेणुकानन्दस्य धीरनन्दस्य द्रोणस्य गौतम कुमारनं सहकुटुम्बानं गौतमगोत्रस्य फणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनागेशनं सहकुटुम्बानं सूर्यकुलगोत्रस्य राजेन्द्रनं सुरेकनन्दस्य शिवरामकृष्णप्रसन्नन्दस्य श्रुतिनन्दस्य बालाजीप्रसन्नं कलावतीनं सहकुटुम्बानं धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणिनन्दस्य श्रीधनवर्मनन्दस्य लक्ष्मीश्रुतिनन्दयानन्दस्य ऋषीनं सहकुटुम्बानं वरिष्ठगोत्रस्य वेङ्कटसोमराजुनन्दस्य शिल्पानं धियानं अर्जुनं सहकुटुम्बानं दिवत्सरगोत्रस्य जगन्मोहननन्दस्य भावनं साईमानसनं भारतनं सहकुटुम्बानं राजनगोत्रस्य श्रीकल्याणनन्दस्य सुधाराणीनन्दस्य श्रीवैष्णवनं सहकुटुम्बानं रेणुलगोत्रस्य अश्विनरेड्डिनन्दस्य पावननन्दस्य डीरेड्डिनन्दनं सहकुटुम्बानं वेदालगोत्रस्य राकेशं सहकुटुम्बानं वनालगोत्रस्य दुर्गाप्रसन्नं सुभलक्ष्मी यशवन्तवेङ्कटसायकुमारं चाणक्य गौरीप्रियं सहकुटुम्बस्य अग्निमित्रं श्रुतिनन्दस्य आरुष्णन्दस्य ज्ञानेश्वरनन्दस्य रत्नमारणं सहकुटुम्बानं परिगोत्रस्य अनिलकुमारं च भगिजनं गुणार्दिनं गुणवर्धनं सहकुटुम्बानं परिगोत्रस्य अनिलकुमारनन्दस्य अत्यस्वप्नानन्दस्य दीक्षानन्दस्य वाञ्छिकानन्दस्य चन्द्रकलानं सहकुटुम्बानं चिरुगुडगोत्रस्य मोहनरेड्डनन्दस्य सुचितानन्दस्य श्रीलवनीतनन्दस्य श्रीलक्ष्मणनन्दस्य राजारेड्डिनं सहकुटुम्बानं कवंडलगोत्रस्य रंगीगुणं च मंगमनं चायरंगुणं तुलसीनं सहकुटुम्बं तिरुचट्टगोत्रस्य वेङ्कट गुरुचरं कार्तिकं च मधुरिमानन्दस्य महालक्ष्मी चैतृतीनन्दस्य श्रीनिवासरावणन्दस्य सत्यवतीनं सहकुटुम्बानं काप्रवेणुगोत्रस्य हरिनन्दस्य संयमनन्दस्य कृष्णनन्दस्य गंगावाणीनन्दस्य श्रीकान्तनन्दस्य मुरळीनं ज्योत्सनं सहकुटुम्बानं पतिरामगोत्रस्य राधाकृष्णनन्दस्य ममतानन्दस्य दीपकनन्दस्य वैशालीनन्दस्य वेङ्कटरावणन्दस्य लीलानन्दस्य सहकुटुम्बानं
सुकुलेडिगोत्रस्य श्रीकान्तनाम्नस्य उमातानाम्नस्य श्रेयान्नाम्नस्य मुकुन्दराम अनुराधानां सह कुटुम्बानां कौलिनिगोत्रस्य श्रीनिवासराजनाम्नस्य कृष्णकुमारनाम्नस्य हृषिकेशनाम्नस्य श्रीलक्ष्मीनाम्नस्य नवीननाम्नस्य अभिज्ञानां सह कुटुम्बानां रेचलगोत्रस्य चन्द्रशेखरनाम्नस्य माधुरीनाम्नस्य साईकृष्णनाम्नस्य वज्रमानं सह कुटुम्बानां पार्वतीगोत्रस्य पुल्लयनाम्नस्य हेमातानां शैलनाम्नस्य भार्गवनां चारुहासनं जुगतेजानां सह कुटुम्बानां कौंडिन्यगोत्रस्य श्रीधरगौणाम्नस्य ललितानाम्नस्य हर्षवर्धनाम्नस्य प्रणयनां सह कुटुम्बानां गिरिचक्रगोत्रस्य प्रभाकरनाम्नस्य वाणेश्वरनाम्नस्य नागेश्वरनां सह कुटुम्बानां कौंडिन्यगोत्रस्य नरसिंहनाम्नस्य सुमित्रनाम्नस्य लक्ष्मीपतिनाम्नस्य गीतानाम्नस्य वेदानाम्नस्य आराध्यानां सह कुटुम्बानां पुलिगोत्रगोत्रस्य दొడ్డवेंकटेश्वरनाम्नस्य वेंकटरत्ननाम्नस्य रमेशनाम्नस्य सह कुटुम्बसनातनगोत्रस्य श्रीनिवासनाम्नस्य पूर्णिमानाम्नस्य राहुलनाम्नस्य रम्यश्रीनाम्नस्य सह कुटुम्बानां कलिचक्रगोत्रस्य वेंकटेश्वरनाम्नस्य लक्ष्मीनाम्नस्य वेंकटसायिजनां सह कुटुम्बानां मराठगोत्रस्य विजयकुमारनाम्नस्य नागराज संतोषकुमारनाम्नस्य सालिना श्रेयानाम्नस्य साईकरं राजेश्वरनं सह कुटुम्बानां गुंटकुलगोत्रस्य नागराजनाम्नस्य कृष्णवेणनाम्नस्य विनीतानाम्नस्य नक्षत्रानां रवनाम्नां सह कुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासनाम्नस्य धनलक्ष्मीनाम्नस्य आदित्यनाम्नस्य पार्थसारथनं सह कुटुम्बानां कृष्णगोत्रस्य विवेकानन्दस्य संगीतानन्दस्य अंकितनाम्नस्य कृतिकानन्दस्य सह कुटुम्बानां कौंडिन्यगोत्रस्य सुनीलनाम्नस्य श्रीकरणं धीरजनं सञ्जनं सह कुटुम्बानां वेङ्कटेश्वरस्य विजयगोपालनाम्नस्य लक्ष्मीकुमारं शरच्चन्द्रनाम्नस्य राशसिद्धान्तिचन्द्रनं सह नितीश्वरगोत्रस्य नागभूषणं च ललितनाम्नस्य वीरेन्द्रं सुमर्षिणम् आश्रितं मनीषम् आद्यरमयानं सह कुटुम्बानां योगगोत्रस्य कुमारबाबुनाम्नस्य प्रशान्तरं यदुवेदकुमारनाम्नस्य वेङ्कटनामकुमारं सह कुटुम्बानां संगमगोत्रस्य मधुसूदननाम्नस्य पद्मावतीनाम्नस्य हरिप्रसादनाम्नस्य मधुरानाम्नस्य गगनानचन्द्रवती दर्शनं देवीशां सह कुटुम्बानां पैडिपालगोत्रस्य अमरेन्द्ररेड्डं लिङ्गारेड्डनाम्नस्य वसुमतीनाम्नस्य विजयभास्करेड्डं मणिप्रियं धन्यरेड्डं अन्विरेड्डं सह कुटुम्बानां यनिशेट्टगोत्रस्य किरणकुमारनाम्नस्य माधवनं चिन्मयतं लिङ्गन्नं सुभद्रेणं सह कुटुम्बानां भागदलगोत्रस्य लिङ्गन्नाम्नस्य लावण्यनं मणिहासनं सह कुटुम्बानां चंडेश्वरगोत्रस्य विद्यावदनस्य विक्रान्तनाम्नस्य भगवानाम्नस्य मनाश्विनं हर्षिनं सह कुटुम्बानां वेणुगोत्रस्य महादेवनं सह कुटुम्बराडगोत्रस्य शेखरललितं दीक्षां सह कुटुम्बानां कपिलमहर्षिगोत्रस्य राजेश्वरं पुष्पाणाम् अभिषेकम् आश्रितं सतिप्रियं सह कुटुम्बानां मातृगोत्रस्य वेङ्कटगोपालकृष्णं सत्यवायनागसुन्दरनाम्नस्य वेङ्कटसूर्य अच्युतरामसुब्बनिलाहरिप्रियं सह कुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनाम्नस्य महाराजं लक्ष्मीकान्तं सह कुटुम्बानां वस्फुरेलगोत्रस्य सैनानाम्नस्य महादेवनं सह कुटुम्बानां कलांशगोत्रस्य धर्मेन्द्रनं शोभानं हर्षनं राधिकानं सह कुटुम्बानां नितीशनं सह कुटुम्बानां परिपालगोत्रस्य बलसाई कृष्णनाम्नस्य वेङ्कटरमणानाम्नस्य दुर्गालक्ष्मीनाम्नस्य मणिकण्ठनाम्नस्य नागलक्ष्मीनं सह कुटुम्बानां भार्गवऋषिगोत्रस्य वंशीकृष्णनाम्नस्य ललितं सह कुटुम्बानां गजपतिगोत्रस्य भट्टाभि रामारावनाम्नस्य बालसरस्वतीनाम्नस्य रविकुमारनाम्नस्य लक्ष्मीनाम्नस्य आदित्यरामनं सह कुटुम्बानां रेचलगोत्रस्य नरसयनं च ललितं च वरुणकुमारं धर्मस्य मण्डलं सह कुटुम्बानां अक्षितरगोत्रस्य सुब्रह्मण्यनाम्नस्य पल्लवीनाम्नस्य नव्येश्वरं साईशरणनाम्नस्य सह कुटुम्बानां विनायकगोत्रस्य श्रीनिवासं दिव्यां भरतेनं सह कुटुम्बानां पेडेश्वरगोत्रस्य अशोकनाम्नस्य प्रेमलतानाम्नस्य राहुलं राकेशं चरणं निलमं निर्मलकुमारं दिवाकरं अनितनं सह कुटुम्बानां बसवेश्वरगोत्रस्य रमेशकुमारनाम्नस्य शिवरामं कार्तिकनं सह कुटुम्बानां तमिळगोत्रस्य कृष्णानं शिवरामं सह कुटुम्बानां मातृगोत्रस्य आदित्यनां निहारिकानं सह कुटुम्बानां चैगोल्डगोत्रस्य श्रीधररेड्डनाम्नस्य कचन लक्ष्मणाम्नस्य सन्तोषेट्टि जयशेट्टि सह कुटुम्बानां चलुलगोत्रस्य महेन्द्र यादवनाम्नस्य कुमारनं देहानं सायशरणं महेशं मल्लिकार्जुनं पद्मनां सह कुटुम्बानां कौशिकगोत्रस्य लोककुमारं संगीतकुमारं ज्ञानं सह कुटुम्बानां शिवचगोत्रस्य सूर्यकुमारनाम्नस्य वशानाम्नस्य महाजनं सञ्जीवनं सह कुटुम्बानां जनार्दनगोत्रस्य बालगं जनाबाबुनाम्नस्य आनन्दनाम्नस्य रतननाम्नस्य श्रीलक्ष्मणाम्नस्य महूलिका श्रीलक्ष्मणं सह कुटुम्बानां वेदरसगोत्रस्य रामलक्ष्मणाम्नस्य श्रीधरलक्ष्मणं श्रीलक्ष्मणं अन्नपूर्णां सह कुटुम्बानां आर्यगोपालगोत्रस्य वेङ्कटस्वामिनाम्नस्य पद्मावतीनाम्नस्य नित्यस्वरं मारुतिं निगमनं येङ्कपालं सह कुटुम्बानां आनन्दरसगोत्रस्य रतननाम्नस्य राजेश्वरं सह कुटुम्बानां अक्षितरगोत्रस्य नरसिंहरावनाम्नस्य स्वप्नानाम्नस्य लक्ष्मीकान्तनाम्नस्य
हेमन्तनन्दस्य लक्ष्मीनन्दस्य साई शारदानं सह ब्रह्मसनातनगोत्रस्य वेङ्कटेश्वरगोत्रस्य वेङ्कटरेड्डनन्दस्य जयदेवीनन्दस्य मण्डितनं सह ब्रह्मानं देशलगोत्रस्य राघवेश्वर राहुलन्दस्य रमा देवीनन्दस्य रविकृष्णनन्दस्य देवदेव धन्यनागशैश्वरं सह गौडचक्रगोत्रस्य वेणुमगनन्दस्य मोहिनीशन्द्रनन्दस्य नित्यशैश्वरं जयत्रशैश्वरं सह ब्रह्ममन्त्रशिवोत्रस्य श्रीनिवासनन्दस्य मञ्जुनानन्दस्य साईकृष्णनन्दस्य अखिलानन्द सहब्रह्मणं काशीपुरशिवोत्रस्य निखिलनन्दस्य अनूशानं सहब्रह्मणं पालकुलगोत्रस्य महेन्द्ररेड्डिनन्दस्य गीतानन्द ऋषिकरेड्डं सहब्रह्मणं चण्डोजगोत्रस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य शिवस्वामिनन्दस्य सहब्रह्मणं वीरस्वामिनन्दस्य लक्ष्मीनन्दस्य सहब्रह्मण्य शिवगोत्रस्य शङ्करराजनन्दस्य शैलजानन्दस्य ओङ्कारनन्दस्य शिवानीनन्दस्य सहब्रह्मण्य पुणिकरगोत्रस्य वेङ्कटनारायणनन्दस्य दिशावित्रिनन्दस्य यतिराज श्रीनिवासनन्दस्य मोहिनीनन्दस्य सहब्रह्मण्य पैरिवारगोत्रस्य कोटवीरवेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य साईदुर्गाप्रसादनन्दस्य वेङ्कटतेजानन्दस्य सहब्रह्मण्य नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वातिराणीनन्दस्य ऋषिकानन्दस्य ऋषिकानन्द सहब्रह्मण्यगोत्रस्य भानुप्रकाशानन्दस्य नागरेखानन्दस्य योगाश्वरीनन्दस्य पाण्डुनन्दस्य भाग्यम्मानन्दस्य सहब्रह्मण्य अक्षन्द्रगोत्रस्य भिक्षभजनन्दस्य सत्यम्मानन्दस्य श्यामकुमारनन्दस्य साईकुमारनन्दस्य स्वातिनन्दस्य सहब्रह्मण्य गार्गीगोत्रस्य श्रीनिवासनन्दस्य वसन्तनन्दस्य निहितनन्दस्य नितेशनन्दस्य सहब्रह्मण्य गणापुरगोत्रस्य साईलुनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसादनन्दस्य अञ्जनीनन्दस्य साईगिरिधरनं सङ्गीतनं सहब्रह्मण्य कौलिनिगोत्रस्य पारिजातनन्दस्य वेङ्कटेशनन्दस्य मञ्जुनाथ लक्ष्मीप्रसादनं सहब्रह्मण्य वसुकुलगोत्रस्य सप्तनन्दस्य नागचन्द्रनन्दस्य यतिनं सहब्रह्मण्य मात्रे कौलिनिगोत्रस्य वेङ्कटकृष्णमणिनन्दस्य अञ्जनी विजयकुमारनन्दस्य विष्णुतेजकार्तिकनन्दस्य सहब्रह्मण्य कौलिनिगोत्रस्य प्रदीपनन्दस्य पद्मावतिनन्दस्य वासन्तनन्दस्य बालमहेशं सहब्रह्मण्य यन्नमहादेवगोत्रस्य विनोदनन्दस्य अनिलानं सहब्रह्मण्य उप्पिलगोत्रस्य राजेन्द्रनन्दस्य अर्चनानन्दस्य कीर्तनन्दस्य ओङ्कारनं सहब्रह्मण्य श्री भगवता अग्नेय भगवती चरंद्री देवी पोषमदेवता पूजार्चकस्य ओम ध्यानं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणोऽस्ते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थम् अक्षतां समर्पयामि पादयोः पाद्यं समर्पयामि पुष्पं समर्पयामि यज्ञोपवीतम्बरं पवित्रं यदावदेत्य सहजं पुरस्ताद्वादिशमन्दिरं रजमञ्जशुभ्रं यज्ञोपवीतम्बरमस्मितः यज्ञोपवीताकरम् अक्षरान्नर्पयामि अलङ्करणार्थं पुष्पं समर्पयामि उमासुतश्रेष्ठा पुष्पा विभाषिता पूताभ्रं पवित्रेण पूता सूर्यस्य लक्ष्मीः ओम श्रीमात्रे नमः नानाविध परिमलपत्र पुष्पपूजा करिष्ये ओम ओम प्रकृत्ये नमः विकृत्ये नमः विद्याय नमः श्रद्धाय नमः विभूत्ये नमः चरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्माय नमः पद्माय नमः जये नमः स्वाहाय नमः स्वधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मी नमः नित्यपुष्पे विभावर्ते नमः नित्ये नमः नित्ये नमः दीप्त्याय नमः वसुदाय नमः वसुदारण्ये नमः कमलाय नमः कान्ताय नमः कामाक्षे नमः लोकसंभवाय नमः अनन्तराय नमः बुद्धये नमः नगाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः लोकशोकविनाशिने नमः धर्मणयाय नमः करुणाय नमः लोकमाते नमः पद्मप्रिये नमः पद्महस्ताय नमः पद्माक्षये नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः धनाय नमः पद्ममालाधराय नमः देव्ये नमः पद्मन्ये नमः पद्मनन्दिन्ये नमः पुण्यनन्दाय नमः सुप्रसन्नाय नमः प्रसादाविमुख्ये नमः प्रभाय नमः चन्द्रचन्द्र सहोदरी नमः चतुर्भुजाय नमः इंदिराय नमः इंदुशेखराय नमः आह्लादाय नमः भूषे नमः शिवाय नमः शिवकट्ये नमः सत्ये नमः विमलाय नमः विष्णुजन्ये नमः दारिद्र्यनाशिने नमः प्रीतिपुष्करिण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः विल्वल्याय नमः वरारोहाय नमः ऐश्वर्ये नमः सुन्दराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः धनदान्यगत्ये नमः हृदये नमः श्रीनाथोम्याय नमः नृपवेशवदानन्दाय नमः वरलक्ष्म्ये नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रगन्याय नमः जयाय नमः मंगलादेव्यै नमः विष्णुवाक्य सरस्वत्यै नमः नारायण नमः शिवाय नमः दारिद्र्यहन्त्रिण्ये नमः सर्वभद्रवारिण्ये नमः
दुर्गाय नमः महाकाल्याय नमः ब्रह्मविष्णुरत्नाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्यै नमः ॐ जातवेदस्य नमः सोममरापि यतो निदहाति वेदः स नः परजे दुर्गा नमिस्वा नावेव सन्दन्तरिता चेज्ञेतामग्निवर्णान्तमसाज्यमक्षि वैरोचने कर्मफलेषु दुष्टान् दुर्गान् देवीं शरणमहं प्रपद्ये अतरसितरसेवमः अग्ने त्वं पालयानव्यो अस्मान् स्वस्ति प्रति दुर्गा नमिस्वा ओवस्त्रप्रदिवे बाहुबलानां पूर्वे भवात् तद्यायतयोः विश्वारिणो दुर्गः जातवेदस्यन्दन्नावादु इदाविवर्षि अग्ने अत्रिवन्मनसा गृणामि अस्माकं भूतविदाधनूनां स्वतनायुधगुं सह मानमुग्रमग्निगुं हुमेम परमार्धस्थात् सनाः परिषु दुर्गा निस्माक्षामद्देवो अदितुविदातिज्ञे प्रश्नोशिवमेभ्यो अग्नरेशुधनाच्च होतानं येषुदच्चे स्वाञ्च आग्ने धर्मं विप्रिय स्वाश्वभ्येजसो भगमाय दश्व गोदुरदृष्टमय योनिषत्यन्तवे इन्द्रविष्णुरनिन्द्रदेवानागस्य विष्णुमहिनं मतानं वैष्णवीं लोकसमाद्यन्तां कात्यायनाय विष्णवे कन्याकुमारीधीमहि तन्नो दुर्गे प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो हिमावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यान्यन्यं विन्दे यङ्गामस्सम्पुरुषाणः अश्वपूर्वान् रथमद्यामस्तिनादप्रबोधिनीं श्रियं देवीं वह्वये श्रीर्माध्येजेश्वरम् हंसो अस्फुटामिरण्यप्राकारा मातरं चरन्ति दृक्तां तर्पयन्ति पद्मेशुतां पद्मवर्णं तामिह वह्वये श्रीचन्द्रां प्रभासामिह साचरन्ति प्रियं लोके देवदुष्कामदारां तां वर्धिनीं श्रामहं प्रपद्ये लक्ष्मीर्मेणस्य दान्तां मने आदित्यवर्णे तपसोति जातो वनस्पतिस्तवृक्षोयविल्वः तस्य फलानि तपसामृतन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उभयतमां देवतगः कीर्तिश्च वनिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमतिं ददातु मे क्षुद्धिपातामलज्येष्ठामलक्ष्मीर्नोदयान्यहं नभूतमसवृद्धिं च सर्वान्निर्मलमेघुहातुरन्धद्वारान्तरादुरजां नित्यपुष्टान्तरीश्रीं ईश्वरीं सर्वभूतानां तामिह वह्वये श्रीर्मे भजतु लक्ष्मीर्मे नसतु नरसक्का ममापूतिं पादः सत्यमसीमहि वदोनामोपमन्नस्यामये श्रीरामितः कर्तमेन प्रजाभूतम् एतमवकर्तमां श्रियं भाषय मेकुले महतरं वर्तमानिमे माता श्रेतुदीर्घानि दिक्तेतपसमेन्द्रे देवीं मातरप्रियं वाते मेकुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां धन्मयीं लक्ष्मीं जातवेदो उमावः आर्द्रां पुष्करिणीं द्रां जकर्णीं पुष्टिं विकलां वर्तमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो उमावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं तपोतं गावो दास्योस्वान् निवेदं पुरुषाणां यशोचित्रेदो भूत्वा जुहुयादाज्यमङ्गलं श्रियः पद्यसच्चन्त श्रीरामसहसंयुपेतम् आनन्दकर्तमस्यैवादित्येतैर्विश्रुतार्थे अस्तेऽत्र यः पुत्रा सेन्द्रियते दुदेवता पद्मानि पद्मपूर्वपद्माक्षी पद्मसम्भवे ब्रह्मानन्दरसपद्माक्षी येन दोक्तं वदाम्यहं नस्तदायि च बोधायि धनदायि महाधने धनं मेषदां देवी सर्वगामादिते पुत्रपौत्रधनधान्यं हस्तस्वाजाभिगौरदं प्रजानां भवजिमाता आयुष्मङ्गलोकिमां चन्द्राभां लक्ष्मीमीशानां सूर्याभां प्रियमेश्वरीं चन्द्रसूर्याग्निशर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वर्णं धनमस्मृते वयनते यसोमं विपसोमं विपदुरुद्रः सोमन्दनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न दमात्सर्यं न रोगो न सुभामतिः भवन्ति कृतमन्यानां भक्तानां श्रीयोक्तं जपेतुतं परिषन्तु देवि पावरदिवो अभ्रस्य विद्युतः रोहन्तु ते सर्वबीजान्यपत्रं हद्विषो ओदयि पद्मप्रिये पद्मे पद्मास्ते पद्मालये पद्मनाय दाक्षि विश्वप्रिये विष्णुमानवोदयत्पादवत्रं मैदनिरत्वं यादा पद्मादनस्तारुडकैजली पद्मपत्रायुदाक्षि मन्दिरावर्तनादिस्तनभामिता सुप्रवत्सुरोत्तरीयं लक्ष्मीर्दिव्ये गणेन्द्रैर्मणिगणनिधितैः स्नापिताय मुकुन्दैः नित्यं वा पद्महस्तामोहतु गृहे नमानस्य गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रतनयां श्रीगङ्गधामेश्वरीं दासीपूर्णमस्योवनितां लोकैकदीपाङ्गुरां श्रीमन्नन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां विद्यालक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीरवरलक्ष्मीश्च प्रसन्ना मधुरवरान्तु शोभासनं भीतिमुद्रां हरेर्वहन्तीं कमलासनस्तां बालाजकोटित्र
महालक्ष्मी च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात्। ध्यायामि पर्यादं प्रेमात्मनः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि। धूपम् नैवेद्यं भूर्भुवस्वः सवितवरे मध्ये मध्ये पाणिं हस्तवृक्षाल्यं पादवृक्षाल्यं सिद्ध आश्रयं समर्पयामि। ताम्बूलातं अक्षतान् समर्पयामि। कर्पूरनीराजनम् आसनीयं समर्पयामि। ओम मंत्रपुष्पं राजाधिराजाय कृते राहिने नमो वयं वै श्रवणाय क्रमाय तमें कामान् कामकामाय मश्चं कामेश्वरो वै श्रवणोस्तातो कुबेराय वै श्रवणाय महाराजाय नमः। ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरोतमः तत्सरति भूतेषु गुहायां विसमुदिशत्वं यज्ञस्वं वशत्कारस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापति वन्दापहापोज्योतिरसमृतं ब्रह्मा भूर्भुवस्सुरं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवं वेदोक्तसुवर्णदिव्यमन्त्रपुष्पमर्प्यं प्रदक्षिणम् यानि कानि च पापानि जन्मान्तर्गतानि जातानि रक्षन्ति प्रदक्षिणं पदे पदे पापोऽहं भवन्नाहं पापात्मा पापसम्भवात्राहि मां प्रयादेव शरणागतवतरान्यतां च नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन दक्षिणकेसरी आवाहयेदेव प्रदक्षिणनमस्कार साष्टाङ्गनमस्कार अपराधनमस्कार पूजा अर्पयामः। तदगिनं क्रियाहीनं भक्तिहीनं परमेश्वरी यद्